नमः सखिवेंजराय तुकेवदेवतीनां पतये नमो नमो हरिकेशायोपवेदिने पुष्टानां पतये नमो नमो भूषाय व्याधिने नानां पतये नमो नमो भवस्यैते जगतं पतये नमो नमो दयादतायिने क्षेत्राणां पतये नमो नमः सूताय हन्तये वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो वान्तये वरत्राहो खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमः उचे घोखाय अरण्यदेशे पतीनां पतये नमो नमः कृष्णादावते स्वानां पतये नमो नमः सामानाय व्याधिनीनां पतये नमो नमो निखङ्गे खगभयवस्त्रेणां पतये नमो नमो ऋषेरवे प्रियानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो विवेकवेस्त्रेणां पतये नमो नमो ऋषेरवे पतये नमो नमः पतये नमो नमः उष्णीनां पतये नमो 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 आयुषेभ्यो ऋतुभ्यो नमो नमो विषेभ्यो नमो नमो सुभाभ्यो जागृतभ्यो नमो नमः आशयानेभ्यायासेनेभ्यो नमो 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 श्रेभ्यो सर्वभ्यो नमो नमो आभ्यादिनेभ्यो विधिभ्यो नमो नमो गणेशभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो राधेभ्यो राधपतिभ्यो नमो नमो कृष्णेभ्यो कृष्णपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेभ्यः सेनाधिपतिभ्यो